स्तोत्रम्। मार्कण्डेय उवाच शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवम् अनादिमध्यनिधनम् एतदक्षरमव्ययम् तदेव ते प्रवक्ष्यामि रूपं हरिहरात्मकम् यो विष्णुः स तु वै रुद्रः यो रुद्रः स पितामहः एकामूर्तिस्त्रयो देवाः रुद्रविष्णुपितामहाः वरदालोककर्तारः लोकनाथाः स्वयंभुवः अर्धनारीश्वरास्ते तु व्रतन्तीव्रं समास्थिताः यथा जले जलं क्षिप्तं जलमेव तु तद्भवेत् रुद्रं विष्णुः प्रविष्टस्तु तथा रुद्रमयं भवेत् अग्निमग्निः प्रविष्टस्तु अग्निरेव यथा भवेत् तथा विष्णुं प्रविष्टस्तु रुद्रो विष्णुमयं भवेत् रुद्रमग्निमयं विद्यात् विष्णुः सोमात्मकस्मृतः अग्निशोमात्मकं चैव जगत्स्थावरजङ्गमम् कर्तारौ चापहर्तारौ स्थावरस्य चरस्य तु जगतः शुभकर्तारौ प्रभविष्णु महेश्वरौ कर्तृकारणकर्तारौ कर्तृकारणकारकौ भूतभव्यभवौ देवौ नारायणमहेश्वरौ जगतः पालकावेतौ एतौ सृष्टिकरौ स्मृतौ एते चैव प्रवर्षन्ति भान्ति वान्ति सृजन्ति च एतत्परतरं गुह्यं कथितन्ते पितामह यश्चैनं पठते नित्यं यश्चैनं शृणुयान्नरः प्राप्नोति परमं स्थानं रुद्रविष्णुप्रसादजम् देवौ हरिहरौ स्तोष्ये ब्रह्मणा सह संगतौ एतौ च परमौ देवौ जगतः परमाप्ययौ रुद्रस्य परमो विष्णुः विष्णोश्च परमः शिवः एक एव द्विधा भूतः लोके चरति नित्यशः न विना शङ्करं विष्णुः न केशवं विना शिवः तस्मादेकत्वमायातौ रुद्रोपेन्द्रौ तु तौ पुरा नमो रुद्राय कृष्णाय नमः संहतचारिणे नमः षडर्धनेत्राय सद्विनेत्राय वै नमः नमः पिङ्गलनेत्राय पद्मनेत्राय वै नमः नमः कुमारगुरवे प्रद्युम्नगुरवे नमः नमो धरणीधराय गङ्गाधराय वै नमः नमो मयूरपिच्छाय केयूरधारिणे नमः नमः कपालमालाय वनमालाय वै नमः नमस्त्रिशूलहस्ताय चक्रहस्ताय वै नमः नमः कनकदण्डाय नमस्ते ब्रह्मदण्डिने नमश्चर्मनिवासाय नमस्ते पीतवाससे नमोऽस्तु लक्ष्मीपतये उमायाः पतये नमः नमः खट्वाङ्गधाराय नमो मुसलधारिणे नमो भस्माङ्गरागाय नमः कृष्णाङ्गधारिणे नमः श्मशानवासाय नमः सागरवासिने नमो वृषभवाहाय नमो गरुडवाहिने नमस्त्वनेकरूपाय बहुरूपाय वै नमः नमः प्रलयकर्त्रे च नमस्त्रैलोक्यधारिणे नमोऽस्तु सौम्यरूपाय नमो भैरवरूपिणे विरूपाक्षाय देवाय नमः सौम्येक्षणाय च दक्षयज्ञविनाशाय बलेर्नियमनाय च नमः पर्वतवासाय नमः सागरवासिने नमः सुररिपुघ्नाय त्रिपुरघ्नाय वै नमः नमोऽस्तु नरकघ्नाय नमः कामाङ्गनाशिने नमस्त्वन्धकनाशाय नमः कैटभनाशिने नमः सहस्रहस्ताय नमो सङ्ख्येयबाहवे
नमः सहस्रशीर्षाय बहुशीर्षाय वै नमः। दामोदराय देवाय मुञ्जमेखलिने नमः। नमस्ते भगवन् विष्णो नमस्ते भगवन् शिव नमस्ते भगवन् देव नमस्ते देवपूजित। नमस्ते सामभिर्गीत नमस्ते यजुभिः सह नमस्ते